टिं टिं पटिं पडमरोपाणौ सदा यस्य वै फुं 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 गतसर्पजालहृदयं घं च घण्टाण्डवम् वं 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 गतवं वं वहनं कारुण्यपुण्यात्परा भं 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 गतभं भं वनयनं ध्यायेत्दिवां शङ्करं यावत् तोयधरा धरा धर्धरा धारा धरा भूधरा यावत् चारु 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 चमरं चामीकरं चामरं यावत् रावण राम राम रमणं रामायणे श्रूयतां तावत् भोग विभोग भोगमतुलं योगायते नित्यसः यस्याग्रे द्राट द्राट तृट् तृट्मबलं टं टटं टं टटन्टं तैलं तैलं तु तैलं कुकुमं खं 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 सखं खं डं सं टुडं सं चकितं भोपकं भोयनालां गायस्ते प्रगाहे सौसत्सौलः पातु चन्द्रचूडः गात्रं भस्मसितं सितं च हस्तं हस्ते कपालं सितं खटवाङ्गं च सितं सितश्च वृषभाकर्णे सिते कुण्डले गङ्गाफने सिता जटा पुष्पतेश्च नन्दरः सितो मूर्धनि सोऽयं सर्वसितो दधातु ध्रुवं पावक्षयं सर्वदा पावक्षय